मुगाशिपोनस्तमनाभव विज्यं धनुकवर्धिनो विषयो भाणवागं मदहामनेशन्निष्णेषु आपुरुषनिषङ्गतिः या देहे धर्मीडुष्टमहस्ते भवोभते धनुभूतया स्मः विश्वलक्ष्ममलक्ष्मय बाहुभ्यां तव बन्धने परिदे बन्धनो ये चिरस्माहं धनस्य विश्वतः नमः नमस्ते हस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बक त्रिपुराहन्तकाय त्रिकालाग्निकालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिव श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्येषान्तपतये वृक्षेभ्यो हरिकेशेभ्यो तस्विञ्जराय पद्धीनां बधे नमो नमः वधुषाय विद्याय तानां बधे नमो नमः हरिकेशायो भवीतिने भक्तानां बधे नमो नमः भवद्भहे ते जगतां बधे नमो नमः रुद्रायातराविने क्षेत्राणां बधे नमो नमः श्रोतायाहन्त्याय वनानां बधे नमो नमः रोहितायस्तपतहे वृक्षाणां बधे नमो नमः मन्त्रिणे वाणिजाय कक्षाणां बधे नमो नमः भुवन्तहे वारिविस्तृतौषधीनां बधे नमो नमः उच्चैर्घोषाय ग्रन्थयते पत्तेनां बधे नमः कृष्णवेदाय धावते तत्त्वानां बधे नमः नमस्तः मानाय यादिनीनां बधे नमो नमः ककुभागिनिसञ्जने सेनानां बधे नमः निषङ्गिणयशुचिमरेदस्कराणां बधे नमो नमः वञ्चते परिवञ्चते अस्तायोनां बधे नमो नमः नतेरवे परिकरायान्यानां बधे नमः यदा विद्योदिदागं तद्योनस्मरान् बधे